श्रीमद्रामायणे सुन्दरकाण्डे षष्ठः सर्गः। स निकामं विमानेषु विषण्णः कामरूपधृत् विचचार पुनर्लङ्का लाघवेन समन्वितः। आससादात लक्ष्मीवान् राक्षसेन्द्रनिवेशनं प्राकारेणार्कवर्णेन भास्वरेणाभिसंवृतं रक्षितं राक्षसैर्भीमैः सिंहैरिव महद्वनं समीक्षमाणो भवनं चकाशे कपिकुञ्जरः रूप्यकोपहितैश्चित्रैः तोरणैर्हेमभूषितैः विचित्राभिश्च कक्ष्याभिः द्वारैश्च रुचिरैर्वृतं गजास्थितैर्महामात्रैः शूरैश्च विगतश्रमैः उपस्थितम् असंहार्यैः हयैः स्यन्दनयायिभिः सिंहव्याघ्रतनुद्रानैः दान्तकाञ्चनराजतैः घोषवद्भिर्विचित्रैश्च सदा विचरितं रथैः बहुरत्नसमाकीर्णं पराद्यासनभाजनं महारथसमावासं महारथमहास्वनं दृश्यैश्च परमोदारैः तैस्तैश्च मृगपक्षिभिः विविधैर्बहुसाहस्रैः परिपूर्णं समन्ततः विनीतैरन्तपालैश्च रक्षोभिश्च सुरक्षितं मुख्याभिश्च वरस्त्रीभिः परिपूर्णं समन्ततः मुदितप्रमदारत्नं राक्षसेन्द्रनिवेशनं वराभरणसंह्रादैः समुद्रस्वननिष्वनं तत्राजगुणसम्पन्नं मुख्यैश्च वरचन्दनैः महाजनैः समाकीर्णं सिंहैरिव महद्वनं बेरीमृदङ्गाभिरुतं शङ्खघोषविनादितं नित्यार्चितं पर्वहुतं पूजितं राक्षसैः सदा समुद्रमिव गम्भीरं समुद्रमिव निस्वनं महात्मनो महत्वेश्म महारत्नपरिच्छदं महारत्नसमाकीर्णं ददर्श स महाकपिः विराजमानं वपुषा गज अश्वरथसङ्कुलं लङ्काभरणमित्येव सोमन्यत महाकपिः चचार हनुमांस्तत्र रावणस्य समीपतः गृहात् गृहं राक्षसानाम् उद्यानानि च वानरः वीक्षमाणो ह्यसंस्त्रस्तः प्रासादां च चचारसः अवप्लुत्य महावेगः प्रहस्तस्य निवेशनं ततोऽन्यत् पुप्लुवे वेश्म महापार्श्वस्य वीर्यवान् अतमेघप्रतीकाशं कुम्भकर्णनिवेशनं विभीषणस्य च तथा पुप्लुवे स महाकपिः महोदरस्य च गृहं विरूपाक्षस्य चैव हि विद्युज्जिह्वस्य भवनं विद्युन्मालेस्तथैव च वज्रदंष्ट्रस्य च तथा पुप्लुवे स महाकपिः शुकस्य च महावेगः सारणस्य च धीमतः तथा चेन्द्रजितो वेश्म जगाम हरियूतपः जम्बुमाले सुमालेश्च जगाम भवनं ततः रश्मिकेतोश्च भवनं सूर्यशत्रोस्तथैव च वज्रकायस्य च तथा पुप्लुवे स महाकपिः धूम्राक्षस्य च सम्पातेः भवनं मारुतात्मजः विद्युद्रूपस्य भीमस्य घनस्य विघनस्य च शुकनासस्य वक्रस्य शटस्य विकटस्य च
ह्रस्वकर्णस्य दंष्ट्रस्य रोमशस्य च रक्षसः युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य रक्षसः विद्युज्जिह्वेन्द्रजिह्वानां तथा हस्तिमुखस्य च करालस्य पिशाचस्य शोणिताक्षस्य चैव हि क्रममानक्रमेणैव हनुमान् मारुतात्मजः तेषु तेषु महार्हेषु भवनेषु महायशाः तेषां वृद्धिमतां वृद्धिं ददर्श स महाकपिः सर्वेषां समधिक्रम्य भवनानि समन्ततः आससादात लक्ष्मीवान् राक्षसेन्द्रनिवेशनं रावणस्योपशायिन्यो ददर्श हरिसत्तमः विचरन् हरिशार्दूलो राक्षसीर्विकृतेक्षणाः शूलमुद्गरहस्ताश्च शक्तितोमरधारिणीः ददर्श विविधान् गुल्मान् तस्य रक्षपते गृहे राक्षसांश्च महाकायान् नानाप्रहरणोद्यतान् रक्तान् श्वेतान् सितां चापि हरितां च महाजवान् कुलीनान् रूपसम्पन्नान् गजान् परगजारुजान् निष्ठितान् गजशिक्षायाम् ऐरावतसमान्युधि निहन्त्रून् परसैन्यानां गृहे तस्मिन् ददर्श सः शरदश्च यथा मेघान् श्रवतश्च यथा गिरीन् मेघस्तनितनिर्घोषान् दुर्दर्शान् समरे परैः सहस्रं वाहिनीस्तत्र जाम्बूनदपरिष्कृताः ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने शिपिका विविधाकाराः स कपिर्मारुतात्मजः हेमजालपरिच्छन्नाः तरुणान् आदित्यवर्चसः लतागृहाणि चित्राणि चित्रशालागृहाणि च क्रीडागृहाणि चान्यानि दारुपर्वतकानपि कामस्य गृहकं रम्यं दिवागृहकमेव च ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने समन्दरगिरिप्रज्ञं मयूरस्थानसङ्कुलं ध्वजयष्टिभिराकीर्णं ददर्श भवनोत्तमम् अनेकरत्नसङ्कीर्णं निधिजालसमावृतं धीरनिष्ठितकर्मान्तं गृहं भूतपतेरिव अर्चिर्भिच्चाभिरत्नानां तेजसा रावणस्य च विरराजात तद्भीष्म रश्मिमानिव रश्मिभिः जाम्बूनदमयान्येव शयनान्यासनानि च भाजनानि च शुभ्राणि ददर्श हरियूतपः मद्वासवकृतक्लेदं मणिभाजनसङ्कुलं मनोरमम् असम्बाधं कुबेरभवनं यथा नूपुराणां च घोषेण काञ्चीनां निनदेन च मृदङ्गतलघोषैश्च घोषवद्भिर्विनादितं प्रासादसङ्गादयुतं श्रीरत्नशतसङ्कुलं सुव्यूढकक्षं हनुमान् प्रविवेश महागृहम्। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे षष्ठः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।